కృష్ణయజుర్వేదం సంహిత భాగం మొదటి కాండ 4వ ప్రశ్న ప్రారంభము. ఓం ఆదదే గ్రావాస్యధ్వరకృద్దేవేభ్యో గంభీరమిమమధ్వరం కృత్యుత్తమేన పవిరేంద్రాజసో మగుముసుషుతం మధుమంతం పజస్వంతం వృష్టివనిమింద్రాజత్వా వృత్రఘ్న ఇంద్రాజత్వా వృత్రధర ఇంద్రాజత్వా విమాతిఘ్న ఇంద్రాజత్వా ఆదిత్యవత ఇంద్రాజత్వా విశ్వదేవ్యావతే శ్వాత్రాస్థవృత్రదురో రాధో కూర్తా అమృతస్య పత్నైస్తాదేవీర్దేవత్రే మంజజ్ఞం దత్తోపహూత సోమస్య పిబతోపహూతో జుష్మాకం సోమపిబత జత్తే సోమదివిజ్యోతిరిజత్పృథివిజాంజదురావంతరిక్షే తేనాస్మై యజమానా జోరురాజా పృథ్యధిదాత్రేవోచోధిషణే వీడు సతీ వీడజేథ మూర్జం దధాథ మూర్జం మే దత్తం మావాగుమహిగుముసిషం మామాహిగుముసిష్టం ప్రాగపాగుదగధరాక్తాస్వాదిశాదావంతం వనిశ్వర యత్తే సోమాదాభ్యన్నామజాగృహి తస్మై తే సోమ సోమాజ స్వాహా ఘాతస్పతజే పవస్వా జన్వృషా వృష్ణో అగుముషుభ్యాంగభస్తి పూతో దేవో దేవానాం పవిత్రమసి येषां भागोचितेभ्यस्त्वा स्वाङ्कृतोऽसि मधुमतेर्न इषत्कृति विश्वेभ्यस्त्वेन्द्रियेभ्यो दिव्येभ्यः पार्थिवेभ्यो मनस्त्वाष्टूर्वन्तरिक्षमन्विः स्वाहा त्वा सुभवः सूर्याय देवेभ्यस्त्वामरीचिपेभ्य एष तेजो न प्राणाय त्वा उपयामुगृहीतोऽस्यन्तर्यच्छमघवन् पाहि सोममुरुष्यराजस्तमिषो जजस्वान्तस्ते तथा विद्यापा पृथिवी अंतरुर्वन्तरिक्षकं सजोषा देवैरवरैः परैश्चान्तर्यामे मघवन्मादयस्वस्वाङ्कृतोऽसि मधुमतेर्न इषत्कृति विश्वेभ्यस्त्वेन्द्रियेभ्यो दिव्येभ्यः पार्थिवेभ्यो मनस्त्वाष्टूर्वन्तरिक्षमन्विः स्वाहा त्वा सुभवः सूर्याय देवेभ्यस्त्वामरीचिपेभ्य एष तेजो निरपानाय त्वा आवाजो भूषशुचिपा उपनः सहस्रन्ते निहितो विश्ववारा उपोते अंधो मध्यमयामि यस्य देवदधिषे पूर्वपेयम् उपजामुगृहीतोऽसि भाजवेत्वेन्द्रवायू इमे सुताः उपप्रजोभिरागतमिन्दवो वामुशन्तिः उपजामुगृहीतोऽसीन्द्रवाजुभ्यां त्वैषते ज्योतिस्तजोषाभ्यां त्वा अजं वा अम्मित्रावरुणा सुतः माता वृधा ममेतिह श्रुतगुंहवम् उपजामुगृहीतोऽसि मित्रावरुणाभ्यां पैषतेजो निर्वृताजुभ्यां त्वा यावाङ्कशा मधुमत्यश्विना सूनृतावती अजायज्ञं विमिक्षतम् उपजामुगृहीतोऽस्यश्विभ्यां पैषतेजो निर्माध्वीभ्यां त्वा प्रातर्युजौ विमुच्चेथामश्विनावेह गच्छतम् अस्य सोमस्य पीतये उपजामुगृहीतोऽस्यश्विभ्यां पैषतेजो निरश्विभ्यां त्वा अजं वेनश्चोदजत्पृश्निगर्भात् श्योतिर्जराजूरजसो विमाने इममपागुं सङ्गमे सूर्यस्य शुशुन्न विप्रामतिभिरिहन्ति उपजामुगृहीतोऽसि चण्डाजत्वैषतेजो निर्वीरतां पाहि तं प्रत्नथा पूर्वथा विश्वधेमथा ज्येष्ठतातिं बर्हिषदगुं सुवर्वितं प्रतीथीनं वृजनन्दोहसे गिरासुञ्जयन्तमनुजासु वर्धसे उपजामुगृहीतोऽसि मर्काजत्वैषतेजो निः प्रजाः पाहि जय देवा दिव्यैकादशस्थपृथिव्या मध्यैकादशस्थाप्सशतो महिनैकादशस्थते देवा यज्ञमिमञ्जुषध्वम् उपजामुगृहीतोऽस्याग्रजणोऽसि स्वाग्रजणो जिन्वजज्ञं जिन्वजज्ञमतिमभिसवना पाहि विष्णुस्त्वां पातु विसन्त्वं पाहि इन्द्रियेणैषतेजो निर्विश्वेभ्यस्त्वा देवेभ्यः त्रिपुंसत्रजस्य गणिनो रुजन्तो दिवकुं रुद्राः पृथिवीं च सचन्ते एकादशासो अप्सुषतस्सुतगुंसो मञ्जुषन्तागुंसवनाय विश्वे उपजामुगृहीतोऽस्याग्रजणोऽसि स्वाग्रजणो जिन्वजज्ञं जिन्वजज्ञमतिमभिसवना पाहि विष्णुस्त्वां पातु विसन्त्वं पाहि इन्द्रियेणैषतेजो निर्विश्वेभ्यस्त्वा देवेभ्यः उपजामुगृहीतोऽसीन्द्राजत्वा बृहद्वते वजस्वत उक्थाजुवे यत्त इंद्र बृहद्वजस्तस्मै द्वाजोनिः ओम उपजामुगृहीतोऽसीन्द्राजत्वा बृहद्वते वजस्वत उक्थाजुवे यत्त इंद्र बृहद्वजस्तस्मै द्वा विष्णवे त्वैषतेजो निरिन्द्राजत्वोक्थाजुवे मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृताज जातमग्निं कविगुं सम्राजमतिथिं जनानामासन्नापात्रं जनजन्त देवाः उपजामुगृहीतोऽस्यग्नये त्वा वैश्वानराजध्रुवोऽसि
ध्रुवक्षितिर्ध्रुवाणां ध्रुवतमोच्युतानामच्युतक्षित्तम एष तेजोनिरग्नजे त्वा वैश्वानराय मधुश्च माधवश्च शुक्रश्च शुचिश्च नभश्च नभश्चेषश्चोर्जश्च सहश्च सहस्यश्च तपश्च तपस्यश्चोपजामुगृहीतोऽस्य सगुंसर्पोऽस्य गुंहस्पत्याजत्वा इन्द्राग्ने आगतगुंसुतङ्गीर्भिर्नभो वरेण्यम् अस्य पातं धिजेशिता पजामुगृहीतोऽसीन्द्राग्निभ्यां वैशतेजोनिरिन्द्राग्निभ्यां त्वा ओमासश्चरुषिणी धृतो विश्वे देवास आगता दाश्वागुंसो दासुषस्तुतम् उपजामुगृहीतोऽसि विश्वेभ्यस्त्वा देवेभ्य एष तेजो निर्विश्वेभ्यस्त्वा देवेभ्यः मरुत्वन्तं वृषभं वा प्रधानमकवारिं दिव्यगुंशासमिन्द्रम् विश्वासाहमवसे नूतनायोग्रगुंसहोदामिहतगुमुहुवेमा उपजामुगृहीतोऽसीन्द्राजत्वा मरुत्वत एष तेजो निरिन्द्राजत्वा मरुत्वते मरुत्वागम इन्द्रवृषभोरणाय पिबा सोममनुष्वधं मदाय आसिन्ध्यस्व जठरे मध्व ऊर्मिन्त्वगं राजासि प्रतिवत्सुतानाम् उपजामुगृहीतोऽसीन्द्राजत्वा मरुत्वत एष तेजो निरिन्द्राजत्वा मरुत्वते इन्द्रमरुत्व इह पाहि सोमं यथाचार्यजाते अपि वत्सुतस्य तव प्रणीति तव शूरशर्मन्नाविवासन्ति कवचस्सु यज्ञाः उपजामुगृहीतोऽसीन्द्राजत्वा मरुत्वत एष तेजो निरिन्द्राजत्वा मरुत्वते महागम इन्द्रोज ओजसा पर्जन्यो वृष्टिमागम इव स्तोमैर्वत्सस्य वावृधे उपजामुगृहीतोऽसि महेन्द्राजत्वैष तेजो निर्महेन्द्राजत्वा महागम इन्द्रो निर्वदाचुर्षणिप्रा उत द्विवरुहा अमिनः सहोभिः अस्मद्विजग्वावृधे वीर्याजोरुः पृथुः सुकृतः कर्तृभिर्भूत् उपजामुगृहीतोऽसीन्द्रा उपजामुगृहीतोऽसि महेन्द्राजत्वैष तेजो निर्महेन्द्राजत्वा कदाचनस्तरीरसिनेन्द्रसस्य सुदासुषे उपोपेन्न मघवन् भूय भूय इन्नुते दानन्देवस्य पृच्छ्यते उपजामुगृहीतोऽस्यादित्येभ्यस्त्वा कदाचन प्रजुक्षस्युभेरिपासि जन्मनि स्त्रीयादित्यसवनन्त इन्द्रियमातस्था भूतं दिवि यज्ञो देवानां प्रत्येकसुम्नमादित्यासो भवता मृडजन्तः आभोर्वापि सुमतिर्ववृत्त्यादग्मुहोश्चित्या परिभो वित्तरासतु विवस्व आदित्यैषते सोमपीठस्तेन मन्दस्वतेन तृप्य तृप्त्यास्मते वजन्तर्पजिता रोजा दिव्या वृष्टिस्तया त्वा श्रीणामि वाममध्यसवितर्वाममुष्टो दिवे दिवे वाममस्मभ्यगुंसाभिः वामस्य हि क्षयश्च देवभूरे रजाधिजा वामपादस्यामा उपजामुगृहीतोऽसि देवाजत्वा सवित्रे अदर्थेभिस्तवितः पादिभिष्वगुंसिवेभिरद्यपदि पाहि नो गजम् हिरण्यजिह्वस्सुविता जनव्यसे रक्षामाकीर्णो अघशगुंस ईशता उपजामुगृहीतोऽसि देवाजत्वा सवित्रे हिरण्यपाणिमूतजे सवितारमुपह्वये सचेत्ता देवता पदम् उपजामुगृहीतोऽसि देवाजत्वा सवित्रे सुशर्मास्य सुप्रतिष्ठानो बृहदुक्षे नम एष तेजो निर्विश्वेभ्यस्त्वा देवेभ्यः बृहस्पतिसुतस्य त इन्दो इन्द्रियावतः पत्नीवन्तं ग्रहं गृह्णां यज्ञा इपत्नी वा सजोर्देवेन त्वष्ट्रा सोमं पिबस्वाहा हरिरस्य हारिजो जनो हरिजोऽस्थाता वज्रस्य भर्ता पुष्णे प्रेता तस्य ते देव सोमेष्टजुषस्ततस्तोमस्य शस्तोक्तस्य हरिवन्तं ग्रहं गृह्णामि हरियस्त हरिजोऽर्धाना सह सोम इन्द्राज स्वाहा अग्नाजोकुमुषिपवसा सुगोर्जमिषञ्जनः आरेवाधस्वदुच्छुनाम् उपजामुगृहीतोऽस्यग्नजे त्वा तेजस्वत एष तेजो निरग्नजे त्वा तेजस्वते उत्तिष्ठन्नोजसा सह पीत्वा क्षिप्रे अवेपजः सोममिन्द्रचमूसुतम् उपजामुगृहीतोऽसीन्द्राजत्पौजस्वत एष तेजो निरिन्द्राजत्पौजस्वते तरणिर्विश्वदर्शितोऽस्योतिष्कृतस्य सूर्य विश्वमाभासिरोचनम् उपजामुगृहीतोऽसि सूर्याजत्वा भ्राजस्वत एष तेजो निःसूर्याजत्वा भ्राजस्वते आब्जाजस्वमदिन्तमसोम विश्वाभिरूतिभिः भवानस्तप्रथस्तमः ईजुष्टेजे पूर्वतरामपश्यन् यच्छन्ति मुषसम्मत्यासः अस्माभिरूनु प्रतिजक्ष्या भूदो तेजन्ति ये अपरीशुपस्यानु
ज्योतिष्मतीं त्वा सादजामि ज्योतिष्कृतं त्वा सादजामि ज्योतिर्विदं त्वा सादजामि भास्वतीं त्वा सादजामि ज्वलन्तीं त्वा सादजामि मल्मला भवन्तीं त्वा सादजामि दीप्यमानां त्वा सादजामि रोचमानां त्वा सादजामि जजस्रां त्वा सादजामि बृहज्योतिषं त्वा सादजामि बोधयन्तीं त्वा सादजामि जाग्रतीं त्वा सादजामि प्रजासाज स्वाहा जासाज स्वाहा विजासाज स्वाहा संजासाज स्वाहोज्जासाज स्वाहा अवजासाज स्वाहा शुचे स्वाहा शोकाज स्वाहा तप्यत्वयि स्वाहा तपते स्वाहा ब्रह्महत्याजयि स्वाहा सर्वस्मै स्वाहा चित्तकं संतानेन भवन् यज्ञा रुद्रन्तनिम्ना पशुपतिग्स्थूरहृदयेनाद्यग्मुहृदयेन रुद्रं लोहितेन सर्वं मतस्नाभ्यां महादेवमन्तः पाश्वेन उशिष्टानकुं सिंगेन कोश्याभ्याम् आतिष्ठवृत्तहन्दसं युक्ता ते ब्रह्मणा हरि अर्वासीनकुंसुते मनोग्रावा कृणोतु भग्नुना उपजामु गृहीतोऽसीन्द्राजत्वा षोडशिन एष तेजो निन्द्राजत्वा षोडशिने इन्द्रमिद्धरी वहतो प्रतिधृष्टशवसमृषीणां च स्तुतिरुपयज्ञं च मानुषाणाम् उपजामु गृहीतोऽसीन्द्राजत्वा षोडशिन एष तेजो निन्द्राजत्वा षोडशिने असापि सोम इन्द्रते सविष्ठधृष्णवागैः आत्वा प्रणक्विन्द्रिजकुमरजस्सूर्यन्नरश्मिभिः उपजामु गृहीतोऽसीन्द्राजत्वा षोडशिन एष तेजो निन्द्राजत्वा षोडशिने सर्वस्य प्रतिशीवरी भूमिस्तोपस्थ आधिता स्योनास्मै सुषदा भवजच्छास्मै शर्म सप्रथा उपजामु गृहीतोऽसीन्द्राजत्वा षोडशिन एष तेजो निन्द्राजत्वा षोडशिने महागम इन्द्रो वज्रबाहुः षोडशी शर्म यच्छतु स्वस्ति नो भगवा करोतु हन्तु पाप्मानं योऽस्मान् वेष्टि उपजामु गृहीतोऽसीन्द्राजत्वा षोडशिन एष तेजो निन्द्राजत्वा षोडशिने सजोषा इन्द्रसगणो मरुद्भिः सोमं पिबवृत्रहञ्छूरविद्वान् जहि शत्रुमुरपमृतोऽनुदस्वाथा भजं कृणुहि विश्वतो नः उपजामु गृहीतोऽसीन्द्राजत्वा षोडशिन एष तेजो निन्द्राजत्वा षोडशिने उदुत्यं जातवेदसं देवं वहन्ति केतवः दुषे विश्वाजसूर्यं चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्य अग्नेः आप्राज्यावा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्तस्थुषश्च अग्नेन च सुपथा राजे अस्मान् विश्वान् देवभजनान् विद्वान् योध्यस्पञ्चुहुराडमेनो भूजिष्ठान्ते नम उक्तिं विधेम दिवं गच्छ सुवःपदरूपेण वो रूपमभ्यै विभजसा वज तथो वो विश्ववेदा विभजतु वरिष्ठे अजनाके एतत्ते अग्नेराध ऐकसोमच्युतं तन्मित्रस्य पथा न जत्तस्य पथा प्रेतचन्द्रदक्षिणा यज्ञस्य पथा सुविता न जन्तेर्ब्राह्मणमध्यराभ्या समुषिमारुषेजं पितृमन्तं पैतृमत्यं सुधातु दक्षिणं विशुभः पश्य विजन्तरिक्षं यतस्वतस्तैरस्मद्दात्रा देवत्रा गच्छता मधुमतीयः प्रदाता रमापि शतानवः जास्मान् देवजानेन पठेत सुकृतान् लोके सीदतन्नस्तग्गुस्कृतम् धाता रातिस्तवितेदञ्जुषन्तां प्रजापतिर्निधिपतिर्नो अग्निः त्वष्टा विष्णुः प्रजया सगूरराणो यजमाना द्रविणं दधातु समिन्द्रणो मनसानेषु गोभिस्तकं सूर्यभिर्मघवं सग्गस्वत्या संब्रह्मणा देवकृतं यदस्थितं देवानाकं सुमत्या जिज्ञजानां संवत्ससा वजसा सन्तनोभिरगन्महि मनसा सगं शिवेना त्वष्टा नो अत्र वरिवः कृणो त्वनुमाष्टुतनुभोजद्विलिष्टम् यदद्यत्वा प्रजति यज्ञे अस्मिन्नग्ने होतारमवृणीमहीह अर्धगजारुधभुता समिष्ठाः प्रजानुजज्ञमुपजाहि विद्वान् स्वगावो देवाः सदनमकर्मज आजग्मसवने दञ्जुषाणाः यक्षिवागुंसः पपिवागुंसश्च विश्वे स्नेधस्तवसवो वसूनि यानापः उशतो देवदेवान् तान् प्रेरजस्वे अग्ने सदस्थे वामाना भरमाना हवीगुं शिवसुं धर्मं दिवमातिष्ठतानो यज्ञं गच्छ यज्ञपतिं गच्छ स्वाञ्जोनिं गच्छ स्वाहैषते यज्ञो यज्ञपते सहसूक्तवाकस्तु वीरस्वाहा देवा गातुविदो गातुं विद्वा गातुमितमनसस्पद इमन्नो देवदेवेषु यज्ञज्ञ स्वाहा वातेधाः कुरुगुं हि राजा वरुणश्चकार सूर्याय पन्था मन्वेतवाहु अपदे पादा प्रतिधातवे करुतापवक्ता हृदया विधस्यतु सदन्ते राजन् भिषजः सहस्रमुर्वी गम्भीरा सुमतिष्ठे अस्तु
బాధస్వద్వేషో నిరుడికం పరాజయే కృతంచితేన ప్రముగ్ధస్మదు అభిష్ఠతో వరుణస్య పాశో అగ్నేరనేకమపావివేశ అపాన్నపాత్రతిరక్షన్న సృజందమే సమిధంజక్ష్యగ్నే ప్రతిదే జిహ్వా వృతముచ్చరణ్యేత్ సముద్రే తే హృదయమప్స్వంతః సంత్వావి సంతోషధీరుతాపో యజ్ఞస్య త్వాజజ్ఞపతే హవిర్భిః సూక్తవాకే నమో వాకే విధేమా బభృతనిశంకుణనిచేరుడిశనిశంకుణావదేవైర్దేవకృతమేనో జాతు అవమర్చైర్మర్చకృతమురోరానో దేవరిషస్పాహి సుమిత్రాన ఆప ఓషధజస్సంతు దుర్మిత్రాస్తస్మై భూజా సూర్యోస్మాన్ వేష్టిజంచ భజన్ విష్ణో దేవీరాప ఏషభో గర్భః తం వస్సుప్రీతకము సుభృతమకర్మ దేవేషు నస్తకృతో బ్రూతాత్ ప్రతిజితో వరుణస్య పాశ ప్రత్యస్తో వరుణస్య పాశ ఏధోస్యేతి శ్రీమహి సమితసితేజో మజిధేశ్చపో అన్వచారి సగుమరసేన సమసృక్ష్మై వయస్వాకం అగ్న ఆగమంతం మాసకము సృజవర్చసా యస్వా హృదా కీరిణా మంద్యమానో మర్త్యం మత్స్యో జోహవీమి జాతవేదో యశో అస్మాసుధే ప్రజాభిరగ్నే అమృతత్వమస్యాం యస్మై త్వగము సుకృతే జాతవేద ఉలోకమగ్నే ప్రణవస్యోనం అశ్విరగము సపుత్రిణం వీరవంతం గోమంతకం రజన్నసితే స్వస్తి త్వే సుపుత్ర సపసో వృత్తం కామకాదజః నత్వామింద్రాతిరిచ్యతే ఉక్తే సోమ ఇంద్రం మమాదీథే దీథే మఘవానకము సుతాసః యదేకం సబాధ పితరన్న పుత్రాస్తు మానదక్షా అవసేహవంతే అగ్నేరసేన తేజసా జాతవేదో విరోచసే రక్షోహామి వచాతనః అపో అన్వచారి శకుంరసేన సమసృక్ష్మై భజస్వాకం అగ్న ఆగమంతం మాసకము సృజవర్చసా వసుర్వసుపతిరిః కమస్యగ్నే విభావసు శ్యామతే సుమతావపి త్వామగ్నే వసుపతిం వసూనామభిప్రమందే అధ్వరేషు రాజన్ పయావాజం వాజయంతో దిజే మాభిశ్యామ పృచ్ఛుతీర్మర్త్యానాం త్వామగ్నే వాజసాతమం విప్రావర్ధంతు సుష్టుతం తనోరాస్వ సువీర్యం అజన్నో అగ్నిర్వరివః కృణోత్వయం మృధః పుర ఏతు ప్రభిందన్ అజకం శత్రూంజయతు జర్హుషా నోజం వాజంజయతు వాజసాతౌ అగ్నినాగ్నిః సమిధ్యతే కవిర్గృహపతిర్యువా అవ్యవాడ్జుహ్వాస్య త్వగ్గుహ్యగ్నే అగ్నినా విప్రో విప్రేణ సంసదా సఖా సఖ్యా సమిధ్యతే ఉదగ్నే శుచయస్తవ విద్యోతిషా హరి ఓం. శ్రీకృష్ణ యజుర్వేదం మొదటి కాండ 4వ ప్రశ్న సమాప్తి.